नमस्कारः। संस्कृतानुशिक्षणे भवतां स्वागतम्। अस्मिन् अनुशिक्षणे कारकविभक्तिपरिचयः इति विषयः अस्ति। आदौ कारकम् इति विषयं पठामः। किं नाम कारकम्? यत् क्रियासम्बद्धं तत् कारकम्। पश्यन्तु, अत्र बालकः लिखति इति वाक्यम् अस्ति। अत्र बालकः इति नामपदम्, लिखति इति क्रियापदम्। क्रियापदम् अर्थात् वर्ब। कः लिखति? बालकः लिखति। अत्र लिखति इति क्रियायाः सम्बन्धः बालकेन सह अस्ति। अतः बालकः कारकः अस्ति। अत्र बालकः इति पदं कारकपदम् अस्ति। एवं क्रियायाः सम्बन्धः यत्र भवति तत्र कारकं भवति। अन्यानि उदाहरणानि पश्यन्तु। छात्रः गायति। अत्र छात्रः इति नामपदं गायति इति क्रियापदेन सह सम्बद्धम् अस्ति। अतः छात्रः इति कारकम् अस्ति। बालिका खेलति। खेलनक्रियया सह बालिका इति नामपदं सम्बद्धम् अस्ति। अतः बालिका इति नामपदं कारकम् अस्ति। फलं पतति। पतनक्रियया सह फलम् इति नामपदं सम्बद्धम् अस्ति। अतः फलम् इति नामपदं कारकम् अस्ति। एतद् वाक्यं पश्यन्तु। बालकः कथां लिखति। बालकः इति नामपदं, कथाम् इति नामपदं, लिखति इति क्रियापदं। कः लिखति? बालकः लिखति। बालकः किं लिखति? बालकः कथां लिखति। अत्र लिखति इति क्रियया सह बालकस्य सम्बन्धः अस्ति। अतः बालकः इति पदं कारकपदम् अस्ति। कथा अपि लेखनक्रियया सम्बद्धा अस्ति। अतः कथाम् इति पदम् अपि कारकपदम् अस्ति। किन्तु तत्र किञ्चित् भेदः अस्ति। बालकः इति पदं कर्तृपदम् अस्ति। अतः बालकः इत्यत्र कर्तृकारकम्। कथाम् इति कर्मपदम् अस्ति। कथाम् इत्यत्र कर्मकारकम्। एवं कारके अपि वैविध्यम् अस्ति। कति कारकाणि सन्ति इति जानन्ति वा? 6 कारकाणि सन्ति। तानि सन्ति कर्तृकारकम्, कर्मकारकम्, करणकारकम्, सम्प्रदानकारकम्, अपादानकारकम्, अधिकरणकारकम् इति। इदानीं वयं कर्तृकारकं पठामः। कर्ता इत्युक्ते डुअर अथवा करने वाला। बालकः लिखति इति वाक्ये बालकः इति पदस्य क्रियया सह सम्बन्धः अस्ति। अत्र बालकः इति कर्ता अस्ति। अतः बालकः इति पदं कर्तृकारकम् अस्ति। यत्र कर्तृकारकम् अस्ति तत्र प्रथमा विभक्तेः उपयोगः भवति। अत्र बालकः इति प्रथमा विभक्तिः अस्ति। इदानीं वयं कर्मकारकस्य विषये पश्यामः। यथा बालः पाठं पठति। अत्र पठनक्रिया अस्ति। अत्र बालः कर्ता अस्ति। बालः इति कर्तृकारकम्। बालः किं पठति? बालः पाठं पठति। पठनक्रियायाः सम्बन्धः पाठे अपि अस्ति। अत्र पाठस्य सम्बन्धः कर्मरूपेण अस्ति। यत्र कर्मकारकं भवति तत्र द्वितीया विभक्तिः आवश्यकी। अतः अत्र पाठम् इति द्वितीया विभक्तिपदम् अस्ति। पाठः इति शब्दस्य द्वितीया विभक्तिः अस्ति पाठम्। इदानीं वयं करणकारकं पठामः। करणम् अर्थात् साधनम्, इन्स्ट्रुमेण्ट्। शिक्षकः सुधाखण्डेन लिखति। अत्र का क्रिया अस्ति? अत्र लेखनक्रिया अस्ति। शिक्षकः केन लिखति? शिक्षकः सुधाखण्डेन लिखति। सुधाखण्डेन इत्युक्ते चॉक पीस से, विद चॉक पीस। लेखनस्य साधनं किम्?
लेखनस्य साधनं सुधाखण्डः। लेखनक्रियायाः सम्बन्धः सुधाखण्डः इत्यनेन सह अस्ति। अतः सुधाखण्डः कारकः अस्ति। अत्र करणरूपः सम्बन्धः अस्ति। सुधाखण्डः करणकारकम् अस्ति। यत्र करणकारकं भवति तत्र तृतीया विभक्तिः आवश्यकी। सुधाखण्डेन इति तृतीया विभक्तिरूपम् अस्ति। अधुना सम्प्रदानकारकं पठामः। सम्प्रदानम् अर्थात् दानं, गिविंग। अत्र विद्यमानं वाक्यं पश्यन्तु। माता पुत्राय मधुरं ददाति। पुत्राय इत्युक्ते बेटे को, टू सन। माता किं ददाति? माता मधुरं ददाति। अत्र माता इति कर्तृपदम्, अतः कर्तृकारकम्। मधुरम् इति कर्मपदम्, अतः कर्मकारकम्। अधुना प्रश्नान् पृच्छामि, उत्तरं यच्छतु। माता मधुरं कस्मै ददाति? माता मधुरं पुत्राय ददाति। अत्र दानक्रियायां पुत्रः सम्बद्धः अस्ति, अतः पुत्रः अपि कारकः अस्ति। यः दानं स्वीकरोति सः सम्प्रदानकारकः भवति। अतः पुत्रः दानं स्वीकरोति। पुत्र इत्यत्र सम्प्रदानकारकं भवति। यत्र सम्प्रदानं भवति तत्र चतुर्थी विभक्तिः आवश्यकी। अतः अत्र पुत्राय इति चतुर्थी विभक्तिः भवति। सम्प्रदानकारकविषये ज्ञातवन्तः। इदानीम् अपादानकारकं पठामः। अपादानम् अर्थात् वियोगः, सेपरेशन। वृक्षात् पर्णं पतति। किं पतति? पर्णं पतति। अत्र पर्णम् इति कर्तृपदम् अस्ति। पर्णं कुतः पतति? पर्णं वृक्षात् पतति। वृक्षात् इत्युक्ते पेड़ से, फ्रॉम द ट्री। अत्र पर्णस्य वियोगः वृक्षात् भवति। अत्र वृक्षस्य पतनक्रियया सह सम्बन्धः अस्ति, अतः वृक्षः कारकम् अस्ति। अत्र वियोगः वृक्षात् भवति, अतः वृक्षः अपादानकारकम् अस्ति। अपादानकारकस्य अर्थे पंचमी विभक्तेः उपयोगः भवति। अत्र वृक्षात् इति पंचमी विभक्तिः अस्ति। अपादानकारकविषये ज्ञातवन्तः। इदानीम् अधिकरणकारकं पठामः। अधिकरणम् अर्थात् आधारः, बेस। बालकः आसन्दे उपविशति। कः उपविशति? बालकः उपविशति। बालकः कर्ता अस्ति। बालकः कुत्र उपविशति? बालकः आसन्दे उपविशति। आसन्दे, ऑन द चेयर, कुर्सी पर। अत्र उपवेशनक्रियायाः आधारः कः? उपवेशनक्रियायाः आधारः आसन्दः। अतः स्पष्टमस्ति यत् आसन्दस्य उपवेशनक्रियया सह सम्बन्धः अस्ति। यः आधारः भवति सः अधिकरणं भवति। अत्र आसन्दः अधिकरणं भवति। अधिकरणकारके सप्तमी विभक्तिः आवश्यकी। आसन्दः इत्यस्य सप्तमी विभक्तिः अस्ति आसन्दे इति। एवं षट् कारकाणि भवन्ति। कर्तृकारकं, कर्मकारकं, करणकारकं, सम्प्रदानकारकं, अपादानकारकं, अधिकरणकारकम् इति। कारकाणां कृते या विभक्तिः उपयुज्यते सा कारकविभक्तिः भवति। यत्र कर्तृकारकं तत्र प्रथमा विभक्तिः, यथा शिक्षकः। यत्र कर्मकारकं तत्र द्वितीया विभक्तिः, यथा पारितोषिकम्। यत्र करणकारकं भवति
तत्र तृतीया विभक्तिः यथा हस्तेन। यत्र संप्रदानकारकं भवति तत्र चतुर्थी विभक्तिः यथा छात्राय। यत्र अपादानकारकं भवति तत्र पंचमी विभक्तिः यथा कोशात्। यत्र अधिकरणकारकं भवति तत्र सप्तमी विभक्तिः यथा विद्यालये। पदानि योजयित्वा सम्पूर्णवाक्यं पश्यामः। शिक्षकः पारितोषिकं हस्तेन छात्राय कोशात् विद्यालये ददाति। अस्मिन् वाक्ये सर्वाणि कारकाणि आगतानि सन्ति। इदानीम् उदाहरणं दृष्ट्वा कारकाणाम् अभिज्ञानं कुर्मः। एतत् वाक्यं पश्यन्तु। छात्रः विद्यालयं द्विचक्रिकया अध्ययनाय गृहात् प्रातःकाले गच्छति। अस्मिन् वाक्ये सर्वाणि कारकाणि सन्ति। अत्र प्रश्नमाध्यमेन कारकाणि जानीमः। अधुना प्रश्नं करोमि। कः गच्छति? छात्रः गच्छति। छात्रः इति कर्तृकारकम् अस्ति। प्रथमा विभक्तिः अस्ति। छात्रः कुत्र गच्छति? कुत्र इति प्रश्नेन सह गच्छति इति उपयोगेन उत्तरं कर्मकारके भवति। छात्रः विद्यालयं गच्छति। विद्यालयम् इति कर्मकारकम्। द्वितीया विभक्तिः अस्ति। छात्रः विद्यालयं कया गच्छति? छात्रः विद्यालयं द्विचक्रिकया गच्छति। द्विचक्रिकया इति करणकारकम् अस्ति। तृतीया विभक्तिः अस्ति। छात्रः विद्यालयं किमर्थं गच्छति? छात्रः विद्यालयम् अध्ययनाय गच्छति। अध्ययनाय इति सम्प्रदानकारकम् अस्ति। चतुर्थी विभक्तिः अस्ति। छात्रः विद्यालयं कुतः गच्छति? छात्रः विद्यालयं गृहात् गच्छति। गृहात् इति अपादानकारकम् अस्ति। पंचमी विभक्तिः अस्ति। छात्रः विद्यालयं कदा गच्छति? छात्रः विद्यालयं प्रातः काले गच्छति। प्रातः काले इति अधिकरणकारकम् अस्ति। सप्तमी विभक्तिः अस्ति। एवं प्रकारेण कर्तृकर्मकारकाणां प्रयोगः भवति। पुनः अन्यानि उदाहरणानि पश्यामः। अत्र एकं वाक्यम् अस्ति। पश्यन्तु। माता भोजनं हस्तेन पुत्राय पात्रात् गृहे परिवेशयति। अत्र प्रथमा विभक्तिपदं किम्? पश्यन्तु। माता इति प्रथमा विभक्तौ अस्ति। कर्तृकारकम् अस्ति। कर्मकारके का विभक्तिः भवति? सत्यं। द्वितीया विभक्तिः। अत्र द्वितीया विभक्तिपदं किम्? द्वितीया विभक्तिपदम् अस्ति भोजनम् इति। भोजनम् इति कर्मकारकम्। द्वारा अथवा माध्यमेन इत्यर्थे किं कारकं भवति? आम्, करणकारकं भवति। करणकारके का विभक्तिः भवति? तृतीया। अत्र तृतीया विभक्तिपदं किम्? हस्तेन इति। संप्रदानकारके का विभक्तिः? चतुर्थी विभक्तिः। अत्र चतुर्थी विभक्तिः पदं किम्? पुत्राय इति। पुत्राय इति संप्रदानकारकम् अस्ति। अपादानकारके का विभक्तिः? पंचमी विभक्तिः। अत्र अपादानकारकं पदं पात्रात् इति अस्ति। अधिकरणकारके का विभक्तिः भवति? सत्यं, सप्तमी इति। अत्र सप्तमी विभक्तिपदं किम्? आम्, गृहे इति। वाक्येऽस्मिन् अवशिष्टं पदं किम् अस्ति? परिवेशयति इति। परिवेशयति इति क्रियापदम् अस्ति। षष्ठी विभक्तौ कारकं न भवति। षष्ठी विभक्तिपदस्य क्रियापदेन सह सम्बन्धः न भवति। यथा दशरथस्य पुत्रः वनं गच्छति इति वाक्ये गच्छति इति क्रियया सह दशरथस्य सम्बन्धः नास्ति। दशरथस्य सम्बन्धः पुत्रेण सह अस्ति, न तु क्रियया सह। अतः दशरथस्य इति कारकपदं नास्ति।
एवमेव मम मित्रं नृत्यति इत्यत्र नर्तनक्रियया सह मित्रस्य सम्बन्धः अस्ति, न तु मम सम्बन्धः। अतः मम इत्यत्र कारकत्वं नास्ति। अधुना एतत् वाक्यं पश्यन्तु। दशरथस्य सुतः रामः दण्डकारण्यात् लङ्कां गत्वा युद्धे रावणं बाणेन हत्वा विभीषणाय लङ्काराज्यम् अयच्छत्। अस्मिन् वाक्ये 7 विभक्तयः अपि सन्ति। इदानीं वयं विभक्त्यनुसारं पदानां विभागं कुर्मः। अत्र प्रथमा विभक्तिपदानि कानि? सुतः, रामः इति च। द्वितीया विभक्तिपदानि लङ्कां, रावणं, लङ्काराज्यम् इति च। तृतीया विभक्तिपदं बाणेन। चतुर्थी विभक्तिपदं किम् अस्ति? विभीषणाय। पंचमी विभक्तिपदं दण्डकारण्यात् इति। षष्ठी विभक्तिपदं दशरथस्य इति। सप्तमी विभक्तिपदं युद्धे इति। इदानीम् एतेषां पदानां किं किं कारकं भवति इति पश्यामः। अत्र स्तम्भत्रयम् अस्ति। प्रथमः शब्दानां कृते, द्वितीयः विभक्तीनां कृते, तृतीयः च कारकाणां कृते। अत्र सुतः रामः इति कस्यां विभक्तौ अस्ति? सुतः रामः इति प्रथमा विभक्तौ अस्ति। प्रथमा विभक्तौ कारकं किं भवति? कर्तृकारकं भवति। साधु अग्रे लङ्कां, रावणं, लङ्काराज्यम् एतानि पदानि द्वितीया विभक्तौ सन्ति। अतः एतानि कर्मकारकाणि सन्ति। बाणेन इति तृतीया विभक्तिः करणकारकम् अस्ति। विभीषणाय इति चतुर्थी विभक्तिः सम्प्रदानकारकम् अस्ति। दण्डकारण्यात् इति पंचमी विभक्तिः अपादानकारकम् अस्ति। दशरथस्य इति षष्ठी विभक्तिपदम् अस्ति। अत्र कारकं नास्ति। युद्धे इति सप्तम्यन्तं पदम् अस्ति। अधिकरणकारकम् अस्ति। अत्र वाक्ये दशरथस्य इति षष्ठी विभक्तिपदम् अस्ति। एतत् कारकं नास्ति। किमर्थम् इति जानीमः। यथा दशरथस्य सुतः अयच्छत् इत्यत्र क्रियापदम् अस्ति अयच्छत्। कः अयच्छत्? सुतः अयच्छत्। दशरथस्य सुतः अयच्छत् इत्यत्र अयच्छत् इति क्रियापदेन सह सुतः इति पदस्य सम्बन्धः अस्ति। दशरथ इति पदस्य सम्बन्धः नास्ति। दशरथः इत्यस्य सम्बन्धः केवलं सुतः इत्यनेन सह अस्ति। क्रियया सह सम्बन्धः नास्ति। अतः दशरथस्य इति कारकं नास्ति। षष्ठी विभक्तौ यत् पदं भवति तत् पदं कारकं न भवति। यत्र क्रियासम्बन्धः अस्ति तत्र कारकं भवति। क्रियासम्बन्धः षड्विधः भवति। अतः कारकम् अपि षड्विधं भवति। कीदृशरूपेण क्रियासम्बन्धः भवति इति पश्यामः। कर्तृरूपेण यथा बालकः लिखति। अत्र बालकः कर्तृरूपेण अस्ति। कर्मरूपेण यथा शिक्षकः बालकं पाठयति। अत्र बालकः कर्मरूपेण अस्ति। करणरूपेण यथा स्वामी बालकेन कार्यं कारयति। अत्र बालकः करणरूपेण अस्ति। सम्प्रदानरूपेण यथा माता बालकाय मधुरं ददाति। अत्र बालकः सम्प्रदानरूपेण अस्ति। अपादानरूपेण यथा बालकात् धनं स्वीकरोति। अत्र बालकः अपादानरूपेण अस्ति। अधिकरणरूपेण यथा बालके बुद्धिः अस्ति। अत्र बालकः अधिकरणरूपेण अस्ति। सरलावगमनार्थम् अहम् एकम् उदाहरणं वदामि। अत्र अभिनेता कारकम् इत्यनयोः सादृश्यं दर्शितम् अस्ति।
यः अभिनयं करोति सः अभिनेता भवति। यत् क्रियासम्बद्धम् अस्ति तत् कारकं भवति। उदाहरणार्थं बालकः। कथानुसारम् अभिनेतुः विविधानि रूपाणि भवन्ति, यथा आरक्षकः, चोरः, शिक्षकः, धनिकः, याचकः इत्यादि रूपाणि। क्रियानुसारं कारकशब्दस्य अपि विभिन्नानि रूपाणि भवन्ति, यथा कर्ता, कर्म, करणम् इत्यादि। यथा एकः अभिनेता विभिन्नसन्दर्भेषु विभिन्नवेषान् धरति, तथैव अत्र कारकशब्दः विभिन्नसन्दर्भेषु विभिन्नकारकरूपाणि धरति। यथा बालकशब्दस्य एव विविधानि कारकरूपाणि भवन्ति। यदा अभिनेता विभिन्नरूपाणि धरति तदा तस्य वर्णलेपने, वस्त्रधारणे अपि नियमः भवति। यथा धनिकस्य अभिनयार्थं वैभवोपेतं वस्त्रम् आवश्यकम्, याचकस्य अभिनयार्थं छिन्नवस्त्रम् आवश्यकम्, आरक्षकस्य अभिनयार्थं खाकीवस्त्रम् आवश्यकम्, सैनिकस्य अभिनयार्थं सैनिकसमवस्त्रम् अपेक्षितम् इत्येवं नियमाः भवन्ति। तथैव यदा कारकम् अपि विभिन्नकारकरूपाणि प्राप्नोति तदा तन्निमित्तम् अपि विभिन्नाः विभक्तयः भवन्ति। यथा कर्तृकारकस्य प्रथमा विभक्तिः, कर्मकारकस्य द्वितीया विभक्तिः इत्यादि। यथा बालकः, बालकं, बालकेन इत्यादि रीत्या। पठिताः अंशाः। यत् क्रियासम्बद्धं पदं तत् कारकम् अस्ति। 6 कारकाणि सन्ति। कारकस्य अर्थं सूचयितुं विभक्तिः आवश्यकी। कारकपदस्य या विभक्तिः भवति सा कारकविभक्तिः भवति। षष्ठी विभक्त्यां यत् पदं भवति तत् पदं कारकं न भवति। एतावता कारकपरिचयः समाप्तः। विभक्तिपरिचयः इति अन्यस्मिन् भागे मिलामः। धन्यवादः।